परमात्मने नमः। श्रीमद्भगवद्गीता अधः पाञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमदः शाखम् अश्वत्थं प्राहुरव्ययम् चन्द्रांसि यस्य पर्णानि यस्तवेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्याकाः गुणप्रवृद्ध विषया प्रवालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशास्त्रेण दृढेन चित्वा। अतः पदं तत्परिमार्गितव्यै यस्मिन् गता न निवर्तन्ति भूयात् तामेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिः प्रस्तुता स्फुराणि निर्माणमोह चित्तसङ्गदोषा अध्यात्मनित्य विनिवृत्तकामाः गन्धैर्विमुक्तः सुखदुःखसङ्गैर्गच्छन्यमूढः पदमव्ययं तत्। न तद्वसयते सूर्यो न शाशोऽङ्क न पावकः यद्गत्वा निवर्तन्ते तद्धाम परमं मम। मामैवंश जीवलोके जीवभूता सनातनः मनस्साष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रमातीश्वरः गृहीत्वा इत्वानि संयाति वायुर्गन्धनानि वाशयात्। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायो विषयानुपसेवते। उत्क्रमन्तं स्थितं वापि भुञ्जाननं वा गुणान्वितं विमूढानानुपश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तो प्रकृतात्मानो नैनं पश्यन्त्यचेतसः। यदादिग्यतं तेजो जगद्भासयतेऽखिलम् यच्छन्द्रियमपि यच्छग्नौ तत्तेजो विद्धि मामकम्। गामाविश्य च भूतानि धारायाम्यहमोजसा पुष्णामि चौदशी सर्वः सोमभूत्वरसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पाचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृताज्ञसमापोहं च वेदैः च सर्वैरहमेव वेद्यो वेदेव चाहम्। द्वाविमौ पुरुषौ लोके क्षराक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृताः यो लोकत्रयमाविश्य बिभर्त्याव्यय ईश्वरः। यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः
अतोऽस्मि लोके वेदे च प्रदितः पुरुषोत्तमः। यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् मां सर्वभावेन भारत। इति गुह्यतं शास्त्रम् इति मुक्तं मया नघ। एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगनाम पाञ्चदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। योगेशं सच्चिदानन्दं वासुदेवं वचप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं। श्रीकृष्णं वन्दे जगद्गुरुं। कृष्णार्पणमस्तु।